याते रुद्रशिव तनूरघोनावावकाशिनी अयान्तनुभवचन्दमयो गिरिजन्ताभिजागजीः यामिषं गिरिजन्तकर्ते विवर्चत्तवे शिवं गिरित्रदां कुरुमायुंसे पुरुषं जगत् शिवेदवचतो त्वा गिरिजोच्चावदामसि यथा नः सुमधासत् अद्यवोचदति भक्ता प्रथमो दैव्यो विषय अहीतत्सर्वं जन्मयत्सर्वाज्ञातु धान्यः अदव्यत्ताम्रो अरुणत्वप्रस्तमङ्गलः ये जयवागं रुद्राविदो दिक्तश्रदा सहस्रदो वैशाखं मेडयीमहे असभ्यो असर्पदिकीलग्रीवो विलोकितः उदैरन्धोमादशन्नदशन्नदहार्यः उदैरं विश्वाभूतानि च दृष्टामृडयातिनः नमो अस्त्वनीलग्रीवाय सहस्राक्षाय मीघुटे अथो ये अस्य तत्त्वनोहन्देभ्यो नरन्नमः प्रमुञ्च तन्वनत्वमुपजोरात्रिहोर्ज्यां यात्यदेहत्रयवपराधापगवोववा अवगत्यतनुत्वगं सहस्रोर्गजले जुले जिजीर्यजल्यानामुदा शिवोनस्सुमनाभव विर्यन्ननुक्कभर्तिधो विजल्यो बाणमागुमुदा अनेशन्नर्षे च पुरस्निशङ्कलिः यातेः कर्मेणुक्कमहस्ते बभूवते तनुः तयोस्मान् विश्वतत्त्वमयत्मय परिभुजा नमस्ते अस्मायुधायानाददाय विष्णवे उभाभ्यामुदते नमो मारुभ्यां तव तन्वने परिते तन्वनो हेतिरस्मान् नृणक्तु विश्वतः अथो जयषु चित्तवारे अस्मन्निले हितं नमो हिरण्यवाभवेशे नवम्ये दिशो जपतये नमो नमः भ्यो हरिकेशेभ्यः पशूनां वतये नमो नमः सत्पिञ्जरो जत्पुषीमते पथीनां वतये नमो नमो मभ्युजाय विव्याधिनि ज्ञानां वतये नमो नमो हरिकेशवयोपवीतिने वृत्तानां वतये नमो नमो पतये नमो नमो रुद्राय तथा विनयक्षेत्राणां पतये नमो नमः सूताय नन्द्याय नमो नां पतये नमो नमो तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कृष्णानां पतये नमो नमो वारिवत्सृतायौषधीनां पतये नमो नमः उच्चैर्घोषाय कन्दयते वत्तीगां पतये नमो नमः कृष्णवीराय धावते सर्वनां पतये नमः समानाय व्याधिनः व्याधिनीनां पतये नमो नमः कौवाजनिशङ्गिणे स्तेनानां पतये नमो नमो विशुद्धिमते तस्करान् पतये नमो नमो वञ्चते परिवञ्चते प्राजूनां पतये नमो नमः हरिधरोरण्यानां पतये नमो नमः श्रुताभिभ्यो जिगागं तद्भ्यो मृष्टधवं पतये नमो नमो सिमभ्यो नक्तञ्चरभ्यः प्रगन्धोनां पतये ईदिने गिरिधराजकुलुञ्जानां पतये नमो नमः इषुमद्भ्यो दन्भाभिभ्यश्च भो नमो नमः तन्भारेभ्यः प्रतिपदानेभ्यश्च भो नमो नमः विदृतभ्यश्च भो नमो तेभ्यो विद्यभ्यश्च भो नमो नमः सीनेभ्यश्च यानेभ्यश्च भो नमो नमः ग्रभ्यश्च भो नमः तद्भ्यो धावभ्यश्च भो नमः सभाभ्यश्च भावतिभ्यश्च भो नमो जयभ्योऽश्वपतिभ्यश्च भो नमः नमः व्याधिभ्यो विविद्यन्तेभ्यश्च भो नमः उगणाभ्यश्च गङ्गणीभ्यश्च भो नमो सवतिभ्यश्च भो नमो व्रातेभ्यो व्रातपतिभ्यश्च भो नमो गणेभ्यो गणपतिभ्यश्च भो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो सुल्लकेभ्यश्च भो नमो रथेभ्यो रथेभ्यश्च भो नमो रथेभ्यो रथपतिभ्यश्च भो नमो नमः सेनानिभ्यश्च भो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च भो नमः पक्षभ्यो रथगानेभ्यश्च भो नमः कुलालेभ्यः कर्मालेभ्यश्च भो नमः पुञ्जिष्टेभ्यो निशानेभ्यश्च भो नमः इषुभ्यो धन्वकृभ्यश्च भो नमो शनिभ्यश्च भो नमः च्वभ्यश्च भो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः प्रवर्धिने च अभ्युत्तकेशाय च नमः सहस्राक्षाय च नमो गिरिजाय च विवित्राय च नमो मीधुत्तमाय च सुमते च नमो सत्त्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो प्रथमाय च नमः आसवे च चिराय च नमः शीघ्रियाय च श्रीभ्याय च नमः और्व्याय च वत्सन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पौर्वजाय च परजाय च नमो मध्यमाय च वकल्पाय च नमो
बुद्धियोज च नमः सौम्योज च प्रतिसर्योज च भोजोम्योज च क्षेम्योज च नमः उर्वट्योज च कल्योज च नमः श्लोक्योज च अवधान्योज च भोवन्योज च कक्योज च नमः आधुतेनोज च अधुरतोज च नमः चूराज च वविन्दते च नमो वर्मिने च वरुदिने च नमो बल्मिने च कवचिने च नमः शतधेनोज च नमो तन्दव्याज च खनव्याज च नमो तत्तवे च प्रभृजोज च नमो दौताज च प्रहिताज च नमो निषङ्गिणे च युतिमते च नमः तीक्ष्णे च वे च युतिने सुतन्वने च नभस्रुत्याय च वत्याय च नमः घाट्याय च नीत्याय च नभस्तोत्याय च सरत्याय च नमो नाद्याय च वैनन्दाय च नमः च वट्याय च नमो वट्याय च वट्याय च नमो विद्युत्याय च नमः ईद्र्याय च तप्याय च भोगाद्याय च रेत्याय च नमो वास्तव्याय च वास्तवाय च नमः सौभाय च रुद्राय च नमः सहोद्राय च रुद्राय च नमः शङ्खाय च पशुपतये उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अग्रे जनीयसे विष्णेभ्यो हरिकेशेभ्यो नमः सौराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः प्रियज्ञाय च